ॐ श्री परमात्मने नमः। हरिः ओम्। अथ श्रीमन्नारायणीयं विंशतितमं दशकं ऋषभयोगीश्वरचरितवर्णनं। प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेयराजाधितो हिनाभिः त्वां दृष्टवानिष्टतमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभीष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमर्थ्यमाणः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियाया मधमेरुदेव्यां त्वमंशतो भूर्ऋषभाभिधानः अलोकसामान्यगुणप्रभाविता शेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पतन्ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षणास्मिन् न जप्ना भवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन व्यदधासु वर्षम् जितेन्द्र कमनीं जयन्तीम् अधोत्वहन्नात्मरदाशस्योऽपि अजीजनस्तत्र शुदन्तनोजान् येषां क्षितीशो भरदोग्रजन्मा नवा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलात् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अधा जडोन्मत्तपिशाश्चर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमाणः विकारहीनो विचचारकृत्स्नां महीमहीनात्मरसाभिलीनः शयुव्रदङ्गो मृगकाकचर्यां चिरञ्चरन्नाप्यपरं स्वरूपं तवाहृताङ्कः कुडकाचले त्वं तापान् ममापाकुरुवातनाथ इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनं नाम विंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं मध्योद्भवे भुपयिलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनदुभिः समुपास्यमानं सङ्कर्षणात्मकमधीश्वर संशये त्वाम् भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिः परिणूयमानं कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देव हयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगदे हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्ध ज्ञानप्रदन्नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनिकेतुमाले लीला विशेषललितस्मितशोभनाङ्गं लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमानं तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्ये हृदीचि खलु रम्यकनाम्नि वर्षे तत्वर्षनाथ मनुवर्य सपर्यमाणम्
तैकवत्सलमत्सर हृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमाह्वय औतराहम् आसीनमत्रिधृतिकर्मढकामढाङ्गम् संसेवते पितृगणप्रवरोर्यमायं तन्त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्टाग्रघृष्टघनभृष्ट गरिष्ठवर्ष्मा त्वं पाहि विज्ञनुत यज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सख भारतकण्ठमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिक साधु जनाभिरक्षि नारायणो नरसखः परिपाहि भूमन् प्लाक्षेरुकरूपमयि शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामणि वह्निरूपं क्रौञ्चेम्बुरूपमधवायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करणां लोकाः सर्वै ध्रुवादिभृडुप्रकरैर्ग्रहश्च पुच्छादिकेशव वयवेष्वभिकल्प्यमाणैः त्वं शिंशुमारवपुषा महता महतामुपास्यः सन्ध्यासुरुन्धिनरकं मम सिन्धुशायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरकदा गुरुगेहनाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते